ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु स्वार्थिकप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य द्वितीयः पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। अस्मिन् द्वितीये पाठे सर्वादौ अस्माभिः तत्र सूत्रं पठितं बस्तेर्ढञ् इति। तस्य अर्थः दृष्टः यत् बस्ति इति शब्दात् ढञ् इति प्रत्ययः भवति। इवार्थे प्रतिकृतिः इति तु अत्र न सम्बध्यते इति। तत्र बस्तिरिव बास्तेयं बास्तेयी इति उदाहरणद्वयं तत्र साधितं। ततः शिलायाढः इति सूत्रम् अग्रे अस्माभिः पठितं। शिला इव शिलेयम् इति तत्र पठितं। तत्र अग्रे पठितं योगविभागात् ढञपीत्येके। योगविभागात् तत्र ढञ् अपि भवति, अतः तत्र शैलेयम् इत्यपि रूपं भवति इति केचन कथयन्ति विद्वांसः। ततः शाखादिभ्यो यः इति सूत्रं पठितम्। इवार्थे विद्यमानात् शाखाशब्दात् यप्रत्ययः भवति शाखेव शाख्यः इति। मुखमेव मुख्यः, जघनमेव जघन्यः, अग्र्यः, शरण्यः इत्यादीनि रूपाणि तत्र साधितानि। ततः द्रव्यञ्च भव्ये इति अग्रे सूत्रं पठितं। तत्र भव्यार्थे भव्ये अभिधेये द्रु इत्यस्मात् शब्दात् यत् प्रत्ययः अत्र निपात्यते, अतः द्रव्यम् अयं ब्राह्मणः इति उदाहरणं तत्र अस्माभिः पठितं। ततः तत्र कुशाग्राच्छः इति सूत्रं पठितं। कुशाग्र इति शब्दात् उपमानवाचकात् अथवा इवार्थवृत्तेः तत्र छ प्रत्ययः भवति इति तस्य अर्थः दृष्टः। कुशाग्रमेव कुशाग्रम् इव कुशाग्रीया बुद्धिः इति उदाहरणं तत्र दृष्टं। ततः सूत्रं पठ्यमानम् अस्ति। तस्य नाम अग्रिमं यत् सूत्रं समासाच्च तद्विषयात् इति। अस्य सूत्रस्य पदच्छेदः, पदविभागः, किञ्च अस्य अर्थः अपि दृष्टः। इवार्थविषयात् समासाच्छः स्यात् इति। ततश्च काकतालीयः देवदत्तस्य वधः इति उदाहरणे इति वाक्योदाहरणे तत्र काकतालीयः इति उदाहरणं यदस्माभिः साधनीयं वर्तते, तस्य सिद्धेः क्रमे वयं स्मः। सूत्रस्य अर्थविषये सूक्ष्मतया अस्माभिः चिन्तनम् अपि तत्र कृतम्। अधुना एतदेव उदाहरणमादाय अस्माभिः अग्रे चिन्तनं कर्तव्यं वर्तते। परन्तु तदर्थं गतपाठस्य अन्ते व्याख्यायाः काः पङ्क्तयः अस्माभिः दृष्टाः पठिताः तद् एकवारं वयम् अत्र पश्यामः। तत्र उक्तं काकः कश्चिद् अकस्मात् तालवृक्षस्य मूलं गतः तालफलपतनामृतः, तथैव कश्चित् देवदत्तः अकस्मात् निर्जनप्रदेशे क्वचित् गतः चोरेण हतः। तत्रेदं वाक्यं प्रवृत्तं किम्? काकतालीयः देवदत्तस्य वधः प्रवृत्तः इति। यथा यत्क्षणे काकः आगत्य तालवृक्षस्य अधः उपविष्टः, सः न जानाति स्म मरणं भविष्यति इति। उपरिष्टात् फलं पतितं, तत्रैव सः दिवङ्गतः। एवमेव निर्जनप्रदेशं प्रति देवदत्तः गतः, न जानाति स्म मम मरणमपि अत्र भवितुमर्हति। कश्चन चोरः आगत्य तस्य हननमेव कृतवान्, समाप्ता तस्य कथा।
खलु तथा हि तत्र उक्तं खलु अग्रे किम् अत्र समासार्थगतं सादृश्यम् एकं प्रत्ययार्थगतम् अन्यत् सादृश्यं च भासते तथा हि काकगमनम् इव तालपतनम् इव काकतालमिति समासस्य विग्रहः एषः एतादृशः विचित्रः विग्रहः अस्माभिः प्रथमतया अत्र दृश्यमानः वर्तते एवं खलु घन इव श्यामः इति तु श्रुतं परन्तु घन इव श्याम इव इति न श्रुतम् अत्र तु काकगमनम् इव तालपतनम् इव काकतालं तद्वत् ततः तत्र इवार्थः खलु विवक्षितः तद्वत् अस्य मरणम् अथवा अस्य वधः काकतालीयः वधः इति तत्र उच्यते कथयति एतावान् विशेषः अस्माभिः गतपाठे पठितः व्याख्यायाश्च एतावान् भागः गतपाठे अस्माभिः स्पृष्टः अधुना अग्रे तत्र पाठः नाम अस्य तद्धितेषु स्वार्थिकप्रकरणस्य तृतीयः पाठः अस्माकं क्रमे आरब्धः भवति किञ्च जानीमः वयं यत् तद्धितस्य अन्तिमं प्रकरणम् इदं वयं पठन्तः स्मः अस्तु कथयति अग्रे व्याख्याता अत्र काकशब्दः काकागमनसदृशे देवदत्तागमने लाक्षणिकः इति नाम काकताल इति यत् समस्तपदम् अस्माभिः साधितं खलु तत्र यः काकशब्दः इदानीं नाम तदेव बोधयन् अस्ति कथम् अत्र नाम शब्द तत्र समस्तशब्दः अथवा समस्तपदं यल्लब्धं वर्तते काकताल यस्मात् च प्रत्ययः विधेयः वर्तते तत्र पूर्वपदस्य कः अर्थः उत्तरपदस्य च कः अर्थः तत् कथयन् अस्ति कथयति काकशब्दः काकागमनसदृशे देवदत्तागमने लाक्षणिकः इति नाम लक्षणया अत्र काकशब्दः देवदत्त नाम काकागमनसदृशे नाम काकागमनतुल्ये देवदत्तागमनार्थे लाक्षणिकलक्षणया काकशब्दः अत्र तस्मिन् अर्थे नाम देवदत्तागमनार्थे प्रयुज्यते कथयति तालशब्दस्तु नाम तालशब्दस्तु तालपतनसदृशे चोरागमे लाक्षणिकः इति तालशब्दः तालपतनसदृशं यद् वर्तते चोरस्य आगमनं तदागमने लाक्षणिकः भवति एवं किल अग्रे कथयति काकागमनसदृशं देवदत्तागमनं तालपतनसदृशं चोरागमनम् इति च काकतालम् इति समासात् बोधः अयं बोधः इदं ज्ञानम् इदम् अवगमनं समस्तपदात् भवति इति भावः कथयति यद्यप्यत्र काकतालशब्दयोः नाम काकशब्दः तालशब्दः च यः वर्तते तयोः शब्दयोः मिलितयोः एकत्र अन्वयाभावात् एवं खलु नाम उभयोः एकत्र अन्वयः नास्ति द्वन्द्वसमासो न सम्भवति नाम कथं भोः यदि भवान् एवं कथयति काकागमनम् इव तालपतनम् इव उभयत्र इवार्थं प्रकटयति तर्हि कः समासः अत्र भवता वक्तव्यः द्वन्द्वसमासः उच्यते वा
इति चेत् द्वन्द्वसमासः वक्तुं न शक्यते। तदेव कथयति तत्र कुतः न शक्यते द्वन्द्वसमासः इति उच्यमानं वर्तते। यद्यप्यत्र काकतालशब्दयोः नाम काकताले इति शब्दः यः सिद्धः वर्तते लक्षणां पुरस्कृत्य अस्माभिः तत्र इवार्थपरिकल्पनाम् उभयत्र च कृत्वा यः रूपं यः समासः साधितः वर्तते अथवा यत् समस्तपदं समस्तपदरूपं यत् साधितं वर्तते तत्र तत्र तालशब्दः पतनशब्दश्च यः वर्तते नैव काकशब्दः तालशब्दः च यः वर्तते तयोः मिलितयोः एकत्र अन्वयाभावात् नाम एकत्र एव अन्वयः अपेक्षितः तदा एव तत्र द्वन्द्वसमासं कुर्महे इति पूर्वं पठितमस्ति खलु। द्वन्द्वसमासो न भवति नाम द्वन्द्वसमासस्य अत्र प्रवृत्तिर्न भवति इति द्वन्द्वसमासः न सम्भवत्येव। कुतः परस्पर अन्वयाभावेन असामर्थ्याच्च यथा अन्वयः नास्ति सामर्थ्यं नास्ति सामर्थ्यं यदि नास्ति तर्हि समर्थः पदविधिः इति विरोधः स्यात्। तथापि अस्मादेव विधिबलात् कः विधिबलं किं विधिबलं समासाच्च तद्विषयात् अस्मात् विधिबलात् सुप्सुपा इति समासः केवलसमासः अत्र वक्तव्यः। पूर्वं भूतः भूतपूर्वः इति यथा तद्वत् प्रकृते अपि केवलसमास एव वक्तव्यः इत्युच्यते। तथा च काकतालसमागमसदृशः देवदत्तचोरसमागमः इति समासार्थः इति फलितः अर्थः भवति। समासस्य अर्थः ज्ञातः भवति। तदाह इह काकतालसमागमसदृशश्चोरागमः इति समासार्थः इति मूले पश्यन्तु। नाम काकतालसमागमतुल्यः अथवा सदृशः चोरस्य आगमः भवति। अतः समासार्थः अत्र वर्तते इवार्थः अत्र वर्तते इति भावः। कथयति अत्र चोरसमागमः इत्यस्य चोरेण देवदत्तस्य समागमः इत्यर्थः। एवं खलु चोरः अपि आगच्छन्नासीत् ततः देवदत्तोऽपि आगतः चोरेण सह हत एव। कथयति तदेवं विधात् समासात् नाम एतादृशात् समासात् काकतालशब्दात् नाम काकतालशब्दः यः वर्तते तस्मात् इवान्तरार्थे सादृश्यान्तरे च प्रत्ययः इति। एवं खलु इवान्तरार्थः अत्र वर्तते अथवा सादृश्यान्तरार्थः अत्र वर्तते। एकं तत्र नाम काकस्य मरणम् इव देवदत्तस्य आगमनम्। एवं किल काकागमनम् इव तालपतनम् इव काकतालम् इति उक्तं खलु। नाम काकागमनं किं देवदत्तस्य आगमनं तालपतनं किं देवदत्तस्य मरणम्। एवं खलु अतः इवान्तरद्वयम् अत्र वर्तते। अतः काकतालशब्दात् इवान्तरार्थे नाम अन्यः इवान्तरार्थः इवान्तरार्थः सः कः सः तु तद् देवदत्तस्य मरणम् इति खलु तत्र विवक्षितं। सादृश्यान्तरे च प्रत्ययः इवान्तरार्थे अर्थात् सादृश्यान्तरे इवान्तरार्थे सादृश्यान्तरे च प्रत्ययः नाम इवान्तरार्थे गम्यमाने तत्र सादृश्यान्तरम् अपि वर्तते अतः च प्रत्ययः सम्भवति इति कथयति। तत्र समासात्मककाकतालशब्दभूतप्रकृत्यर्थरूपकाकतालसमागमसदृशदेवदत्तचोरसमागमे सति तालपतनकृतकाकमरणे उपस्थिते उपमानत्वम् इति।
एवं खलु? पुनः पश्यन्तु, तत्र समासात्मककाकतालशब्दः यः वर्तते, समस्तशब्दः यः वर्तते, तद्भूत नाम तालशब्दभूतप्रकृत्यर्थरूप काकतालसमागम सदृशदेवदत्तचोरसमागमे, नाम काकताल इत्यस्य या प्रकृतिः वर्तते तस्याः यः अर्थः वर्तते, एवं खलु? तादृशं काकतालसमागमसदृशं काकतालसमागमसदृशः देवदत्तचोरसमागमः यः वर्तते, तादृशसमागमे सति कालपतनकृतकाकमरणे उपस्थिते उपमानत्वं, तालफलस्य पतनेन यत् काकमरणं जातं वर्तते तादृशे मरणे उपस्थिते अत्र उपमानत्वं गम्यमानम् अस्ति इति भावः। एवं खलु? कथयति देवदत्तवधे चोरागमनकृते, नाम उपमेयत्वं कथमस्ति इति कथयति, देवदत्तवधे चोरागमनकृते उपमेयत्वं च प्रत्ययेन गम्यते इति। एवं खलु? इवार्थत्वं वर्तते काकतालशब्दे, नाम उपमानार्थत्वं वर्तते काकतालशब्दे, उपमेयार्थत्वं वर्तते तत्र चोरागमने कृते, नाम देवदत्तवधे उपमेयत्वं च वर्तते। एवं खलु? तदिदं न उपमेयत्वं यद् वर्तते तद् उपमेयत्वं छप्रत्ययद्वारा गम्यते अथवा अवगम्यते, बुध्यते इति भावः। कथयति ततश्च तादृशचोरसमागमे सति तालपतनकृतकाकमरणसदृशः देवदत्तस्य चोरकृतः वधः इति छप्रत्ययेन लभ्यते। नाम आहत्य अयमर्थः अत्र उदाहरणेन लभ्यते। अर्थः स्पष्टः एव अस्ति, भवन्तः समग्रेण विवरणेन अपि अन्ते इदमेव अत्र प्राप्नुवन्तः सन्ति यत् प्रकृते यथा काकस्य मरणं जातं तालपतनं कारणात् तद्वत् अस्य देवदत्तस्यापि मरणं जातं निर्जनप्रदेशे प्रवेशानन्तरं चोरस्य द्वारा हननात्। कथयति तदाह तत्प्रयुक्त इति मूले पश्यन्तु, तत्प्रयुक्तः कालमरणसदृशस्तु प्रत्ययार्थः इति। कथयति तादृशतालपतनप्रयुक्तः इत्यर्थः। तत्प्रयुक्तः तादृशतालपतनप्रयुक्तः इत्यर्थः। सदृशः इत्यनन्तरं देवदत्तवधः इति शेषः। देवदत्तवधः कथयति तथा च काकतालसमागमसदृशः देवदत्तचोरसमागमः तद्धेतुकतालपतनकृतकाकमरणसदृशश्चोरकृतः देवदत्तवधश्च इत्येवं काकतालीयो देवदत्तश्च इति समासात् बोधः। अयं बोधः अत्र समस्तपदात् जायते इति कथयति। एतदेव अभिप्रेत्य उक्तं भाष्ये काकागमनम् इव तालपतनम् इव काकतालं काकतालम् इव काकतालीयम् इति। अत्र काकतालम् इति इवार्थगर्भितकेवलद्वन्द्वात् न भवति। इवान्तरार्थस्य सादृश्यान्तरस्य अप्रतीतेरित्यलं नाम काकतालम् इति यद्वर्तते, एवं खलु, इति इवार्थगर्भितकेवलद्वन्द्वात्, नाम यस्य गर्भे इवार्थः सम्पन्नः भवति तादृशकेवलात् द्वन्द्वात् अत्र प्रत्ययः न भवति। तत्र कारणं किमुक्तम्? इवान्तरार्थस्य, इवान्तरार्थः यः वर्तते तस्य सादृश्यान्तरस्य अप्रतीतेः, नाम तस्य सादृश्यान्तरस्य अप्रतीतिः तत्र जायते। अतः प्रकृते
केवलद्वन्द्वस्य अयं विषयः नास्ति, अत्र तु भिन्नैव व्यवस्था वर्तते। अत्र तु सुप्सुप अर्थात् केवलसमासः एव ग्राह्यः। अत्र च विधिबलात् नाम एतत् समासाच्च तद्विषयात् इत्यत्र इवार्थे विद्यमानात् समासात् च प्रत्ययः स्यात् इति यद्विधानम् आरब्धं वर्तते तद्विधानं पुरस्कृत्य एव तत्र एतादृशः केवलसमासः अत्र अस्माभिः भवति प्रतिपादनीयः अथवा वक्तव्यः इति भावः। समीचीनम् इति सविस्तरं व्याख्यात्रा तत्र उक्तम्। समीचीनं, परन्तु तत्र अवगमनं तु मूले यद् वर्तते तस्य प्राधान्येन अवगमनाय अस्माभिः यत्नः कर्तव्यः। वस्तुतः तदर्थमेव एतावत् प्रपञ्चनं, परन्तु एतावत्तु वयं सरलतया बुद्धौ स्थापयितुं शक्नुमः एव यत् यथा काकस्य मरणं तद्वत् देवदत्तस्यापि मरणम् इति एवं रीत्या इवार्थत्वे उपस्थिते अथवा इवार्थेन यः समासः सम्पन्नः भवति एवं किल, तादृशसमासात् छप्रत्ययः भवति। अत्र काकतालीयः वधः इति च प्रयोगः सिद्धः भवति इति। सम्यक् ततः उदाहरणान्तरं दीयते। किम्? अजाकृपाणीय इति मूले उक्तं खलु, अजाकृपाणीयः इति। कथमत्र विग्रहः? तादृशः एव समासः अत्रापि वर्तते, यस्मात् च प्रत्ययः जातः वर्तते। अजाकृपाण इति, अजा अपि च कृपाण अनयोः समासः जातः वर्तते। तद्वत् इदमपि उदाहरणं भवति। अजाकृपाणीयः देवदत्तस्य वधः इति तद्वद् एव अत्रापि वक्तव्यं। पश्यामः किं कथयति व्याख्याता। अजागमनम् इव कृपाणपतनम् इव अजाकृपाणम्, एवं खलु? तदिव अजाकृपाणीयः इति इति तु सूक्ष्मतया विग्रहः उक्तः। अग्रे कथयति पश्यन्तु। अजाकृपाणसमागमसदृशः देवदत्तचोरसमागमः समासार्थः। कृपाणपतनप्रयुक्ता अजामरणसदृशः देवदत्तवधः चोरकृतः प्रत्ययार्थः इति। एवं खलु? यथा क्वचित् भित्तौ वा अन्यत्र वा कृपाणः यः वर्तते सः स्थापितः वर्तते। कृपाणं यद् वर्तते तत् स्थापितं वर्तते। खड्गविशेषः कृपाणम् इति खलु उच्यते। इदानीम् अजापि तस्य कृपाणस्य समीपं गतवती, तत् कृपाणम् उपरिष्टात् पतितं वायुवेगेन वा, अथवा यत्र आलम्बितम् आसीत् तत् कृपाणं ततः अनालम्बनं समवाप्य पतितं। तत् तथा रीत्या पतितं तस्याः अजायाः ग्रीवायां, यत् ग्रीवायाः भेदः एव जातः, छेदः एव जातः। अजा न जानाति स्म अत्र मरणं भवितुमर्हति, अथवा उपरिष्टात् अयं खड्गः अथवा इदं कृपाणम् उपरिष्टात् पतेत्, तदेव कथयन् पुनः पश्यन्तु। अजाकृपाणसमागमसदृशः देवदत्तचोरसमागमः समासार्थः। कृपाणप्रयत्नप्रयुक्त अजामरणसदृशः देवदत्तवधश्चोरकृतः। एवं किल?
अथवा तदेव नाम प्रकृते अपि नाम एकं तु अजायाः मरणम् एवं सम्भवति यत् कश्चन तस्याः ग्रीवायाम् आगत्य हननं कुर्यात्, सा कर्तनं प्राप्नोति। परन्तु एकं कदाचित् संयोगवशात् अपि स्यात्। एवमेव अत्र चोरः यः वर्तते तेन कश्चन हननीयः इति नासीत्। देवदत्तोऽपि न जानाति स्म एतं स्थानं प्रति गच्छामि यदि तत्र कश्चन चोरः मम हननं करिष्यति, तद् अकस्मादेव प्रवृत्तम्। अतः देवदत्तोऽपि पृष्टः, तत्र चोरः आदौ एव आसीत्, सः चोरः अपि तस्य हननं कृतवान्। अथवा चोरः अपि भीत्या मां कोऽपि गृह्णीयात्, अतः तस्यापि प्रहारः अभूत्, देवदत्तः मृतः, मरणं प्राप्तवान्। एवं खलु। अतः एव उक्तवान् कृपाणपतनपरियुक्ताजामरणसदृशः देवदत्तवधश्चोरकृतः इति प्रत्ययार्थः इति। अत्र प्रत्ययस्यापि अर्थः भवति, प्रकृतेस्तु भवत्येव, परन्तु प्रकृतेः अर्थे एव प्रत्ययार्थः अपि विधीयते इति विशेषः वर्तते। समीचीनम्। अग्रे कथयति अत्र सर्वत्र अतर्कितोपनत्वं साधारणो धर्मः इत्यत आह इत्याह। किम् अतर्कितोपनत्वम् उपनतत्वम् अतर्कितोपनतत्वं साधारणधर्मः भवति इत्यतः अतर्किते इति मूले पश्यन्तु अतर्कितोपनत इति फलितोऽर्थः। उपनतः अर्थात् उपस्थितः। अतर्कितश्चासौ उपनतश्च अतर्कितोपनतः अथवा अतर्कितोपनतः कश्चन प्रसङ्गः, नाम यस्य तर्कणम् अपि न कृतं भवति, विचारः अपि न कृतः भवति, एवं भविष्यति इति एतादृशं न चिन्तितमपि भवति, तज्जातम् इति फलितः अर्थः उदाहरणस्य सकाशात् लभ्यते इति भावः। अजा न जानाति स्म अत्र गत्वा मरणं भवेत्, कृपाणमपि एतेन उद्देश्येन न पतितं यद् अजा हननीया, तत्तु पतितम्। एवमेव देवदत्तः अपि निर्जनप्रदेशं प्रति प्रविष्टः, अजा यथा कृपाणस्य समीपं गतवती। चोरस्यापि कश्चन हननीयः इति प्राग्योजना नासीत्, परन्तु अकस्मात् दृष्ट्वा तस्यापि प्रहारः अभूत्। यद्यपि खड्गस्तु स्वयं न पतति, कदाचित् वायुवेगेन वा क्वचित् स्थापितः खड्गः उपरिष्टात् पतितः, क्वचित् स्थापितः, सः दिवङ्गतः। एवमेव एषोऽपि तथा, नाम चोरेणापि कश्चन हननीयः इति नासीत्, परन्तु अकस्मात् दृष्टः कश्चन ओह् एषः ममेव अनिष्टं कुर्यात् इति कृत्वा तस्य हननमेव कृतवान् देवदत्तस्य। तदिदं सर्वम् अतर्कितोपनतम्, उपनतं नाम उपनतः नाम उपस्थितः, नाम सर्वोपि अयं फलितः अर्थः अत्र, नाम पूर्वं न तर्कितः भवति, अकस्मात् यत् प्रवर्तते तादृशम् इदं सर्वम् अत्र बोध्यम् इति भावः। समीचीनम् इति अस्ति कश्चन विशेषः अत्र। सम्यक् इदानीं वयं तत्र अग्रिमं सूत्रं पठामः। अस्मिन् सूत्रे एतावदेव अत्र अस्ति, अत्रैव अस्माभिः अग्रे विचाराः संसाध्याः। किमग्रे उच्यते इति चेत् सूत्रं वर्तते, आम्,
शर्करादिभ्योऽण् इत्यस्ति अग्रिमं सूत्रं तत्र। समीचीनं। तर्हि तत्र सूत्रस्य प्रथमं पदं भवति शर्करादिभ्यः इति। ततः द्वितीयं पदं भवति अण इति। एवं किल। ततः तत्र शर्करा आदिः येषां ते शर्करादयः तेभ्यः शर्करादिभ्यः इत्येवं रीत्या अत्र विग्रहः ज्ञेयः। अण् इति तु प्रथमान्तं वर्तते, शर्करादिभ्यः इति पञ्चम्यन्तं वर्तते इत्यपि च वयं जानीमः एव। समीचीनं। ततः प्रकृते किं किम् अनुवर्तते इति चेत् इवे प्रतिकृतौ इत्यस्मात् सूत्रात् इवे इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः इत्येतेषां च अधिकाराणाम् अत्र अनुवर्तनम् अस्ति। सूत्रार्थः ज्ञातव्यः इति चेत् इवार्थे शर्करादिगणे पठिताः शब्दाः ये वर्तन्ते अथवा शर्करादिगणे पठिताः ये शब्दाः वर्तन्ते ते इवार्थे यदा विवक्षिताः भवन्ति तदा तेभ्यः प्रातिपदिकेभ्यः अणप्रत्ययः भवति इति भावः। एवं खलु। ततः कथयति व्याख्याता। अस्तु, नाम उदाहरणप्रपञ्चे प्रवेशात् पूर्वं शर्करादिगणे के शब्दाः सन्ति पठिताः इति एकवारम् आदौ वयं पश्यामः। तत्र उच्यते, गणपाठं पठामः। शर्करा, कपालिका, कपाटिका, कपिष्ठिका, कनिष्ठिका, पुण्डरीका, शतपत्र, गोलोमन्, लोमन्, गोपुच्छ, नराचि, नकुल, सिकता। एते सन्ति तत्र शब्दाः शर्करादिगणे अस्मिन्। व्याख्याता किं कथयति तदादौ पश्यामः। स्वार्थिकाः प्रकृतितः लिङ्गवचनान्यतिवर्तन्ते इति विशेष्य निघ्नता इति भावः। तत्र मूले उदाहरणं दृश्यते खलु, किं शर्करेव शार्करं, शर्करा इव यद्भवति तत् शार्करं भवति। तर्हि शर्करा इव शार्करिकम् अथवा शर्करा इव शार्करी, शार्करिकम् इति तु सर्वथा न भवति यतः अणः प्रसङ्गः। शार्करी इति कुतः न उच्यते? यतोहि यस्मात् प्रातिपदिकात् अत्र प्रत्ययः विहितः, तत् प्रातिपदिकं स्त्रीलिङ्गे वर्तते खलु। तत्र व्याख्याता कथयन्नस्ति, स्वार्थिकाः प्रकृतितः लिङ्गवचनान्यतिवर्तन्ते, नाम प्रकृतितः लिङ्गवचनानि अपि अतिक्रम्य प्रवर्तन्ते, नाम प्रकृतेः एव लिङ्गं प्रकृतेः एव वचनं च तत्र भवति इति नास्ति इति विशेष्य निघ्नते इति भावः। अतः विशेष्यस्य यल्लिङ्गं तदेव वचनम् अत्र कप्रत्ययान्तस्य विशेषणस्यापि भविष्यति। अतः शार्करम् अणिसति शार्करम् इति रूपं तत्र अस्माभिः भवति साधनीयम्। सम्यक्। ततः तत्र आम्, अस्मिन् सूत्रे एतावानेव विशेषः अस्ति। गणे ये अन्येऽपि शब्दाः तत्र वर्तन्ते पठिताः, तान् अन्यान् शब्दान् अपि वयं अण सम्मेल्य अस्मिन् अर्थे, नाम प्रचलिते अर्थे अन्यानि रूपाणि निर्मातुं शक्नुमः। तत्र नास्ति
विशिष्टम् अथवा कठिनं कार्यं। ततः अग्रे उच्यते। सूत्रमस्ति अग्रे। सूत्रञ्च एवं वर्तते। अङ्गुल्यादिभ्यष्ठक् इति। अङ्गुल्यादिभ्यः इति एकं पदं भवति। पञ्चमी विभक्तेः एकवचनमिदं पदं भवति। ठक् इत्यपि इति तत्र प्रथमान्तं भवति। प्रथमाविभक्तेः एकवचनान्तं पदं भवति। समीचीनं। ततः तत्र अग्रे उच्यते इवे इत्येव, अर्थात् प्रकृते इवे प्रतिकृतौ इत्यस्मात् इवे इत्यस्य अनुवर्तनं भवति। प्रत्ययः परश्च ज्ञाप्रातिपदिका तद्धिताः इत्येते च अधिकाराः तत्र अनुवर्तन्ते। समीचीनं। ततः उदाहरणे प्रवेष्टव्यं वर्तते। ततः पूर्वं सूत्रार्थः। सूत्रार्थस्तु समानः एव। कथं नाम इवार्थे वर्तमानाः सन्ति ये अङ्गुल्यादिगणे पठिताः शब्दाः, तेभ्यः शब्देभ्यः अथवा तेभ्यः प्रातिपदिकेभ्यः ठक् प्रत्ययः भवति। प्रत्ययभेदः अस्ति अत्र। उदाहरणे प्रविशामः। इतः पूर्वम् अङ्गुल्यादिगणे के शब्दाः वर्तन्ते तज्ज्ञानाय ऋषिकृतं गणपाठं पश्यामः, पाणिनिकृतं गणपाठं पश्यामः। अत्र गणे अङ्गुली, भरुज, बभ्रु, वल्गु, मण्डर, मण्डल, षष्कुली, हरि, कपि, मुनि, रुह, खल, उदश्वित्, गोणी, उरुस्, कुलिश इति एते शब्दाः अत्र वर्तन्ते। सम्यक्। अग्रे कथयति अङ्गुलिशब्दात् कृदिकारादक्तिनः इति शेषः इति। नाम उदाह्रियते तत्र मूले पश्यन्तु। अङ्गुलीव अङ्गुलिकः, सम्यक्। तर्हि तत्र अङ्गुलीव तत्र अङ्गुलिशब्दात् ठक् प्रत्ययः भवति। एवं खलु। ठकि सति तस्य नाम यः ठक् प्रत्ययः वर्तते सः कित् वर्तते। अतः कित्वात् आदिवृद्धिः भवति। आङ्गुलि ठस्य इकादेशः भवति। आङ्गुलि इक। तदनन्तरं तत्र यस्य च इत्यनेन इकारलोपः भवति। आङ्गुल् इक आङ्गुलिक इति रूपं तत्र सिद्धं भवति। अत्र अङ्गुली इति शब्दः ठगविधानाय दीर्घान्तः स्वीकृतः वर्तते, ह्रस्वान्तः न स्वीकृतः वर्तते। अतः एव व्याख्याता कथयति अङ्गुली शब्दात् कृदिकारादक्तिनः इति ङीष्। अङ्गुल्याः इति प्रयोगः खलु कृतः। अतः यद्यपि ह्रस्व इकारान्तशब्दः यदि स्यात् तर्हि तु अङ्गुलेः इति स्यात्। नैव, परन्तु मूलसूत्रे तु अङ्गुल्याः इत्यपि नास्ति, अङ्गुलेः इत्यपि नास्ति। तत्र तु अङ्गुल्यादिभ्यः इति वर्तते। नाम अङ्गुली इति शब्दस्य आदि इति शब्दे परतः तत्र यण् दृश्यते। अङ्गुली इति शब्दे अन्ते यः इकारः वर्तते। तथापि अत्र उच्यते किमुच्यते अङ्गुलिशब्दात् कृदिकारादक्तिनः इति ङीष्। नाम ङीष् प्रत्ययः भवति। कृदिकारादक्तिनः इति च सूत्रं स्त्रीप्रत्ययप्रकरणे अस्माभिः विस्तरेण पठितं वर्तते। एवं खलु। तर्हि तत्र
आङ्गुलिकः इति उदाहरणं तु अस्माभिः साधितमेव। अग्रे कथयति पूर्ववद्विशेष्यनिघ्नता, नाम स्वार्थिकाः प्रकृतितः लिङ्गवचनान्यति वर्तन्ते इति यदुक्तं तद्वत् प्रकृते अपि विशेष्यलिङ्गता एव विशेष्यनिघ्नता एव बोध्या, विशेष्ये आश्रयत्वमेव अत्र बोध्यम्। अतः अङ्गुलिकः इति उदाहरणं तत्र साधितं। नाम व्याख्यातुः अभिप्रायः कृतिकारादत्तिनः इति उक्त्वा यत् ङीषन्तात् अयं प्रत्ययः वर्तते इति भावः। कः? ठक् इति प्रत्ययः ङीषन्तादेव वर्तते इत्युक्तम्। ङीषन्तादेव इकारान्तात् न इत्यत्र अनापत्तिः का अथवा अनिष्टापत्तिः का इति तु अस्माभिः द्रष्टव्यं वर्तते। सम्यक् तत्र द्वितीयः शब्दः अत्र पठितः गणे भरुज, तस्य उदाहरणं साधनीयं वर्तते। भारुजिकः, मूले उक्तं खलु भरुजा इव भारुजिकः। भरुजा इति तत्र स्त्रीलिङ्गे शब्दः स्वीकृतः वर्तते इति चिन्तयामि। यतः भरुज इति अकारान्तत्वेन दृश्यमानः वर्तते गणपाठे। सम्यक् अकारान्तत्वेन गणपाठे अस्य दर्शनं यदि वर्तते तर्हि तु तत्र प्रकृते नाम तदेव उदाहरणदर्शनं यद् वर्तते तत् स्त्रीलिङ्गे अपि सम्भवति। अतः भरुजा इत्युक्तं। भरुजा इव भारुजिकः इति। आम्, अपि च पूर्वं यद् वर्तते खलु अङ्गुलीव आङ्गुलिकः इति यद् उदाहरणं दर्शितं, तत्र अङ्गुलीव इति ह्रस्वशब्दः गृहीतुं न शक्यते। ह्रस्वान्तः शब्दः गृहीतः तर्हि विग्रहं न कथयेत् तथा अङ्गुलीव इति, तर्हि अङ्गुलिरिव इति कथयेत्। एवं खलु अङ्गुलीव इत्यत्र दीर्घ ईकारान्तः एव शब्दः अत्र स्वीकृतः वर्तते। कृतिकारादत्तिनः इत्यनेन ङीषा च सह शब्दः लभ्यते इति भावः। सम्यक्। ततः भरुजा इव भारुजिकः, भरुजा इत्यत्र स्त्रीलिङ्गे एव स्वीकृतं ताबन्तं। कथयति पूर्ववत् विशेष्यनिघ्नता, नाम तद् विशेष्यमत्र किञ्चन भिन्नं वर्तते, तच्च स्त्रीलिङ्गे वर्तते। अतः अत्र तद्वदेव लिङ्गं भवति इति। भरुजा तत्र भारुजिकः स्त्रीलिङ्गे न पुल्लिङ्गे वर्तते। स्त्रीलिङ्गे तु सः वर्तते यस्मात् शब्दः अत्र विहितः वर्तते। समीचीनम्। अतः क्षन्तव्यः। अन्यत् तु यत् कार्यं वर्तते तच्च वयं जानीमः एव। अर्थात् तत्र भरुजा एतस्मात् ठकि परतः तस्य इकादेशः यस्य चैत्यनेन भरुजा इत्यत्र यः आकारः वर्तते तस्य लोपः भरुज् इकभरुजिक इति रूपं तत्र अस्माभिः सरलतया साधयितुं शक्यते एव, तत्र नास्ति क्लेशः। सम्यक्। अस्तु, इति एतावान् विशेषः अङ्गुल्यादिभ्यष्टक् इति सूत्रे वर्तते। अन्यानि अपि उदाहरणानि गणपाठं दृष्ट्वा अस्माभिः शक्यानि साधयितुम्। ततः अग्रिमं सूत्रम् अधुना पश्यामः। अग्रे सूत्रं वर्तते एकशालायाष्ठजन्यतरस्याम् इति। एकशालायाः इति षष्ठ्यन्तं भवति, ठच् इति प्रथमान्तं भवति, अन्यतरस्याम् इति विभक्तिप्रतिरूपकम् अव्ययं भवति इति। ततः प्रकृते इवे प्रतिकृतौ इत्यस्मात् सूत्रात् इवे इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकाः तद्धिताः इत्येते च अधिकाराः अत्र अनुवर्तन्ते।
सम्यक्। तत्र किं कथयति अग्रे व्याख्याता तत् पश्यामः। पक्षे ठगिति मूले पश्यन्तु किमुक्तम्। एकशालाशब्दात् इवार्थे ठज्वा स्यात्। एवं खलु, नाम इवार्थे विवक्षिते ठज् प्रत्ययः अत्र भवति इति। समीचीनं। पक्षे ठग् अपि भवति। पक्षे ठकः प्रवृत्तिरपि भवति। ठकः प्रवृत्तिस्तु तत्र आदिवृद्धिं प्रापयति कित्वात् किति च इत्यनेन। अग्रे कथयति अन्यतरस्यां ग्रहणं, नाम अन्यतरस्याम् इत्यस्य पदस्य ग्रहणम् अनन्तरकठः क्षन्तव्यः अनन्तरठकः समुच्चयार्थम् इति भावः। एवं खलु, नाम अन्यतरस्याम् इति ग्रहणम् अनन्तरठकः। अनन्तरठको नाम अङ्गुल्यादिभ्यः इत्यनेन ठक् अस्माभिः विहितः वर्तते। तर्हि अनन्तरठकः, अनन्तरं नाम तर्हि अपरः इति एव विवक्षितं स्यात्। नाम अपरः ठक् अपि अत्र प्रवृत्तः भवतु, तस्य समुच्चयः अत्र भवतु। गतसूत्रात् ठकः अपि अत्र उपलब्धः भवतु, ठक् अपि अत्र उपलब्धः भवतु। तदर्थम् अन्यतरस्याम् इति पठितम्। अग्रे कथयति ठज्वा इत्येव सुवचं, नाम अत्र विकल्पेन ठच् भवतु इत्येव अत्र सुवचं वर्तते। नाम अन्यतरस्याम् इति अपेक्षया वा इत्युच्यतां लाघवं खलु भवति। द्विभाषायाः कथनाय तावद् गुरुभूतं दीर्घपदं कुतः क्रियते? यद्यपि क्वचित् तु तादृशगुरुभूतं पदं दृष्ट्वा वयम् अन्यान् विषयान् अपि प्रतिपादयामः, किमपि ज्ञापकं तत्र स्वीकुर्मः, परन्तु अत्र तादृशं किमपि नास्ति। अतः एकशालायाष्ठज्वा इत्यपि सूत्रम् उच्यते यदि क्लेशो नास्ति। तथापि स्वतन्त्रस्य मुनेः नियन्तुम् अशक्यत्वात् सः स्वकीयानि सूत्राणि लेखितुं रचयितुं वा समर्थः कथञ्चिदपि। अस्तु, नाम ऋषिवचने अस्माभिः समन्वयनं कर्तव्यम्। तत्र तर्हि उदाहरणं किम्? एकशाला इव एकशालिकः, ऐकशालिकः, एवं खलु। एकशाला यथा वर्तते तद्वत् कश्चन अन्यः अपि प्रकोष्ठः यदि अस्ति, सः प्रकोष्ठः एकशालिकः, ऐकशालिकः इति उभयतः अपि भवितुम् अर्हति। तर्हि ठचः पक्षे इदम् उदाहरणं भवति। किम्? एकशालिकः। ठजभावपक्षे ऐकशालिकः इति च उदाहरणं भवति। ठजभावपक्षे एवं किल। ततः अस्मिन् सूत्रे तु एतावानेव विशेषः भवति। ठकि परतः वृद्ध्यादीनि कार्याणि इकादेशे सति तत्र यस्यचित् इत्यनेन लोपः इत्यादिकं च अपि वयं जानीमः एव। इदानीम् अग्रिमं सूत्रम् अत्र वयं पठामः। तच्च सूत्रं वर्तते एवं। कर्कलोहितादीकक् इति। सूत्रे द्वे पदे स्तः। कर्कलोहितात् इति एकं पदं भवति, ईकक् इति च अपरं पदं भवति। द्वे पदे अत्र स्तः। सम्यक्। तत्र विग्रहः द्रष्टव्यः। कर्कश्च लोहितश्च। कर्कलोहितं तस्मात् कर्कलोहितात् इतरेतर समास नैव, समाहारसमासः, समाहारद्वन्द्वसमासः अत्र अवगन्तव्यः। तस्मात् अत्र नाम समाहारद्वन्द्वात् अत्र पञ्चमी विभक्तिः, पञ्चमी विभक्तेः च एकवचने इदं रूपं वर्तते कर्कलोहितात् इति। ईकक् इति तु विधीयमानं प्रथमान्तं वर्तते।
सम्यक्। ततः उदाहरणमत्र साधनीयं वर्तते। नैव अत्र किं किम् अनुवर्तते तदपि द्रष्टव्यं खलु। इवे प्रतिकृतौ इत्यतः इवे प्रत्ययः परश्च ज्ञाप्रातिपदिका तद्धिताः इति च अनुवर्तते। सूत्रार्थः द्रष्टव्यः इति चेत् नाम इवार्थे वर्तमानः यः कर्क इति शब्दः अथवा इति प्रातिपदिकम् अथवा लोहित इति प्रातिपदिकं च यद् इवार्थे विद्यमानं भवति तादृशप्रातिपदिकात् ईककप्रत्ययः भवति। एवं खलु। ईककः तत्र प्रवृत्तिर्भवति इति भावः। सम्यक्। ततः तत्र सूत्रार्थस्तु ज्ञातः। अधुना उदाहरणानि साधनीयानि वर्तन्ते। एवं किल। ततः कर्कः शुक्लः अश्वः इति मूले किमुक्तम्? कर्कः अर्थात् शुक्लः अश्वः इति अर्थः। कुतः? अश्वपर्यायेषु सितः कर्कः इत्यमरः। अश्वपर्यायेषु सितः कर्कः नाम श्वेतः अश्वः अथवा शुक्लः अश्वः यः उच्यते सः कर्कः इत्युच्यते। यद्यपि अन्येपि अर्थाः कर्कशब्दस्य वर्तन्ते, परन्तु अश्वार्थोऽपि कर्कशब्दस्य वर्तते। सम्यक्। अतः तत्र उदाहरणम् अस्ति कार्कीकः। ईककप्रत्ययः खलु अस्ति। तर्हि कर्कशब्दात् इवार्थे ईककप्रत्ययः अत्र भवति। कर्कः शुक्लः अश्वः सः इव अर्थात् कर्कः इव तत्र कार्कीकः इति रूपं सिद्धं भवति। कर्कशब्दात् ईकक इति प्रत्ययः भवति। ईकक इत्यस्य ईक इत्येव अवशिष्यते। कर्क ईक यस्येति चेत्यनेन अकारः लोपः अकारस्य लोपः भवति। कर्क ईकक क्षन्तव्यः कर्क ईक कर्की आदिवृद्धिरपि भवति यदा कित्परकत्वं वर्तते। कार्क ईक कार्कीक इति रूपं तत्र सिद्धं भवति। एवं खलु। एवमेव लोहितशब्दोऽपि पठितः। कार्कीकः इति तु उक्तं नाम अयम् अश्वः। लोहितविषये तत्र विशेष्यं किं मूले पठितं वर्तते? लौहितीकः स्फटिकः इति। अयं स्फटिकः लौहितीकः वर्तते। तर्हि विग्रहः कथम् इति चेत् तत्र लोहितः इव इत्येव तत्र विग्रहः उच्यते। अतः लोहितशब्दात् ईककप्रत्ययः भवति। ईककी सति लोहित ईक तदेव पूर्वदेव आदिवृद्धिः भवति। तकारोत्तरवर्तिनः अकारः यः वर्तते उत्तरवर्ती अकारः यः वर्तते तस्य लोपः भवति। अतः लौहित ईक लौहितीक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति लौहितीकः इति प्रयोगः सिद्धः भवति। व्याख्याता कथयति लौहितीकः स्फटिकः तदिदं मूले अपि उक्तं वर्तते। लौहितीकः स्फटिकः इति। एवं खलु। नाम तत्र अयं स्फटिकः यः वर्तते सः लौहितीकः नाम लौहितीकः इत्यस्य कः अर्थः? लोहितस्य इव नाम लोहितवर्णः यः वर्तते तद्वत् अयं स्फटिकः वर्तते। अतः अयं स्फटिकः लौहितीकः इत्यपि व्यवह्रियते। यस्य च सिद्धिः प्रकृतसूत्रेण जाता। एवं खलु। ततः अग्रे कथयन् अस्ति जपापुष्पादिसम्पर्कवशात् लोहितः इत्यर्थः। नाम सः लोहितः कथं सम्पन्नः?
नाम लौहितिकः स्फटिकः यः वर्तते सः लौहितिकः कथं भवितुम् अर्हति इति उच्यते जपाकुसुमादिसम्पर्कवशात् जपाकुसुमानि यानि वर्तन्ते तेषां सम्पर्कवशात् अयमपि लोहितः जातः वर्तते। यतः केचन पदार्थाः तादृशाः वर्तन्ते तेषां पदार्थानां सम्पर्के संसर्गे तिष्ठामः चेत् पर्याप्तं, तेषां वर्णः यः वर्तते सः अस्मत्सु आगच्छति। तर्हि प्रकृतेपि तद्वदेव वर्तते, नाम जपापुष्पादिसम्पर्कवशात् लोहित इति, नाम जपाकुसुम तत्र पुष्पाणि यानि वर्तन्ते, जपापुष्पाणि यानि वर्तन्ते, नाम पुष्पविशेषस्य नाम इदं भवति। तन्मध्ये यदि स्फटिकः स्थापितः तर्हि स्फटिकस्य स्वकीयः वर्णः तु पृथक्तया कोऽपि न भवति। यतः तत्तु नाम स्फटिके अन्तः पश्यामः चेत् किमपि दृश्यते, अथवा स्फटिकात् परतः पश्यामः चेत् तस्यापि तत्र दर्शनं सम्भवति। अतः तस्य रूपं किमपि नास्ति, परन्तु क्वचित् तादृशपुष्पेषु तादृशमालासु यदि इदं स्थापितं वर्तते तर्हि तत्र इत्थं भासते, आम् इदं स्फटिकमपि लोहितमयं वर्तते इति। यद्यपि वस्तुतः तथा तु तत्र न भवति इति। अतः ईककी सति लौहितीकः इति प्रयोगः अत्र सिद्धः इति। सम्यक्। अधुना अग्रे अत्र सूत्रम् अस्माभिः पठनीयं वर्तते। सूत्रं च वर्तते एवम्: पूगान्यो ग्रामणी पूर्वात् इति। तत्र सूत्रस्य पदच्छेदः द्रष्टव्यः। पूगात् इति यदिदं पदं वर्तते तत्पदं पञ्चम्यन्तं वर्तते, पञ्चमी विभक्तेः एकवचनान्तं वर्तते। तदनन्तरं सूत्रे ञ इति प्रत्ययः अपि पठितः वर्तते। ञः प्रथमान्ततया इदं पदं पठितं वर्तते, प्रथमाविभक्तेः एकवचनान्तम् इदं भवति। ततः प्रकृते नाम ग्रामणीपूर्वात् इति यद् अन्तिमं पदं वर्तते तथा न पूगाय् नाम आदौ वर्तते पूगात् इति शब्दः पञ्चम्यन्तः, ञः इति प्रथमान्तं पदं भवति, ग्रामणीपूर्वात् इति पुनः पञ्चम्यन्तं पदं भवति। कथं विग्रहः? ग्रामणीपूर्वः तस्मात् अग्रामणीपूर्वात्, एवं खलु? नाम तत्र ग्रामणी इति पूर्वः यस्य सः ग्रामणीपूर्वः इति विग्रहः क्रियते आदौ। न ग्रामणीपूर्वः अग्रामणीपूर्वः तस्मात् अग्रामणीपूर्वात् इति। इति विग्रहः। प्रकृते प्रत्ययः परश्च ज्ञाप्रातिपदिकात् एते च अधिकाराः अनुवर्तन्ते। व्याख्याता कथयति इवार्थो निवृत्त इति। मूले उक्तमस्ति, उक्तः अयं विषयः अस्ति, इवार्थः निवृत्तः, एवं किल? नाम इवार्थः अत्र न सम्बध्यते। कुतः? व्याख्यानादिति भावः। व्याख्यानं कुतः? व्याख्यानं लक्षणं दृष्ट्वा खलु क्रियते। नाम अत्र इवार्थः नापेक्षितः, इष्टानि न सिद्ध्यन्ति अन्यथा, अतः तस्य निवृत्तिः भवति। कथयति अनियतवृत्तय इति मूले पश्यामः। तत्र उक्तम् इवार्थः निवृत्तः, तदनन्तरं नानाजातीया अनियतवृत्तयः अर्थकामप्रधानाः सङ्घाः पूगाः। नाम आदौ पूगशब्दस्य एव अर्थं कथयन् अस्ति।
अस्माभिः पूगशब्दः यः वर्तते तस्य अर्थः यदि आदौ सुष्ठुतया ज्ञातः स्यात् तदनन्तरम् अत्र सूत्रस्य अर्थः अपि स्फुटतया अत्र ज्ञातः भविष्यति। सम्यक्। तञ्च अर्थं वयम् इतोपि विस्तरेण सूत्रस्य अर्थं विस्तरेण पठित्वा तदनन्तरम् उदाहरणानि च यानि अत्र सम्भवन्ति तानि अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठः अस्माभिः अत्र एव उपसंह्रियमाणः वर्तते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु स्वार्थिकप्रकरणस्यास्य अस्माकं क्रमे एषः तृतीयः तत्र पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।